श्रीप्रयागाष्टकम्। प्रिय भक्तों, महाकुंभ 2025 के पावन पर्व पर आज हम आपको श्री प्रयागाष्टकम स्तोत्र श्रवण कराने जा रहे हैं। यह स्तोत्र मत्स्य पुराण में वर्णित है। कहा जाता है कि इस पावन स्तोत्र को जो भी भक्त श्रद्धा और भक्ति के साथ में श्रवण करते हैं उसके ऊपर गंगा, यमुना एवं सरयू महारानी की अपार कृपा बरसती है तथा साथ ही वह प्राणी ब्रह्मा, विष्णु और शिवजी की कृपा का पात्र हो जाता है। महाकुंभ के दौरान यदि आप श्री प्रयाग धाम में नहीं पहुंच पाते हैं, त्रिवेणी के पावन संगम में डुबकी नहीं लगा पाते हैं, तो घर बैठे श्रद्धा और भक्ति के साथ में प्रयागाष्टक के लिए नित्य श्रवण करें। आपको त्रिवेणी स्नान का पूरा लाभ प्राप्त होगा, पूरा फल प्राप्त होगा। आइए श्रद्धा और भक्ति के साथ में, समर्पण भाव के साथ में इस पावन स्तोत्र को श्रवण करते हैं। मुनियः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैः गुरुतर दुरितानां का कथा मानवानां स भुवि सुकृत कर्तुर् वाञ्छिता वाप्ति हेतुर् जयति विजितयागस् तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः। न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टि विशिष्ट दीक्षा न तारक ज्ञान गुरुरपेक्षा सतीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः। यत्राप्लुतानां नयमो नियन्ता यत्रा स्थितानां सुगति प्रदाता यत्राश्रितानां नत प्रदाता सतीर्थराजो जयति प्रयागः। पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान् मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः। तीर्थावलीयस्य तु कंठभागे दानावलीवल्गतिपादमूले वृतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षि सिद्धा सुकृतान् विज्ञाः
विज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयते प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः। न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः। यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः। पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः। तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयाग। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं
पत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर्जयति विजितयागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः। न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते योदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः। यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः। पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः। तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयाग। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग। तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। मुनयः ऊचुः
सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर्जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरणप्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते योदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्यां सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति श्रुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले वृतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयागा सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयागा तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर्जयति विजितयागस्तीर्थराजः प्रयागः
श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कंठभागे दानावलीवल्गतिपादमूले वृतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयागा सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयागा तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैः गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा
न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रा स्थितानां सुगति प्रदाता यत्राश्रितानां नतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्तप्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्प
कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगते प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयते प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयते प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैः गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगते प्रदाता यत्राश्रितानां रतप्रदाता
सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयानुमुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयागा तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते योदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयानुमुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम्
सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति श्रुतराम तीर्थराज प्रयागः तीर्थावलीयस्य तु कंठभागे दानावलीवल्गतिपादमूले वृतावली दक्षिणपादमूले सतीर्थराजो जयते प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षि सिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयते प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रा स्थितानां सुगति प्रदाता यत्राश्रितानां रत प्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति श्रुतराम तीर्थराज प्रयागः तीर्थावलीयस्य तु कंठभागे दानावलीवल्गतिपादमूले
वृतावले दक्षिणपादमूले सतीर्थराजो जयते प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयते प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगते प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्तप्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयानुमुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्माण्डमध्ये सा जयति सुतरां तीर्थराजप्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले वृतावले दक्षिणपादमूले सतीर्थराजो जयते प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले
सतीर्थराजो जयति प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर्जयति विजितयागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः। न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते यो युदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः। यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः। पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः। तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयाग। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग। तीर्थ
प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर्जयति विजितयागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गङ्गा यमुना प्रमाणं स तीर्थराजो जयति प्रयागः। न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा स तीर्थराजो जयति प्रयागः। चिरं निवासं न समीक्षते योदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः स तीर्थराजो जयति प्रयागः। यत्राप्लुतानां नयमो नियन्ता यत्रा स्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता स तीर्थराजो जयति प्रयागः। पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्यां सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः। तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले स तीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले स तीर्थराजो जयति प्रयागः। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् स तीर्थराजो जयति प्रयागः। तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैर्गुरुतरदुरितानां
गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तार्किकज्ञानगुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते योदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रास्थितानां सुगति प्रदाता यत्राश्रितानां रतप्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्यां सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले वृतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयागा सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयागा तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात् मुनयः ऊचुः सुरमुनिद्विजेन्द्रैः सेव्यते योस्ततन्द्रैः गुरुतरदुरितानां का कथा मानवानां स भुवि सुकृतिकर्तुर्वाञ्छितावाप्तिहेतुर् जयति विजितयागस्तीर्थराजः प्रयागः श्रुतिः प्रमाणं स्मृतया प्रमाणं पुराणमप्यत्र परं
यत्रास्ति गंगा यमुना प्रमाणं सतीर्थराजो जयति प्रयागः न यत्र योगाचरण प्रतीक्षा न यत्र यज्ञेष्टिविशिष्ट दीक्षा न तार्किकज्ञान गुरुरपेक्षा सतीर्थराजो जयति प्रयागः चिरं निवासं न समीक्षते योदारचित्तः प्रददाति चक्रमात् यः कल्पितार्थांश्च ददाति पुंसः सतीर्थराजो जयति प्रयागः यत्राप्लुतानां नयमो नियन्ता यत्रा स्थितानां सुगति प्रदाता यत्राश्रितानां रत प्रदाता सतीर्थराजो जयति प्रयागः पुर्यः सप्त प्रसिद्धा प्रतिवचनकरस्तीर्थराजस्य नार्यो नैकटयान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्याम् सेयं राज्ञी प्रधाना प्रियवचन करी मुक्तिदाने नियुक्ता येन ब्रह्मांड मध्ये सा जयति सुतरां तीर्थराज प्रयागः तीर्थावलीयस्य तु कण्ठभागे दानावलीवल्गतिपादमूले व्रतावली दक्षिणपादमूले सतीर्थराजो जयति प्रयागः आज्ञापि यज्ञाः प्रभोऽपि यज्ञाः सप्तर्षिसिद्धा सुकृतानभिज्ञा विज्ञापयन्ता सततं निकाले सतीर्थराजो जयति प्रयाग सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके लीलातपत्रं वट एक साक्षात् सतीर्थराजो जयति प्रयाग तीर्थराज प्रयागस्य माहात्म्यं कथयिष्यति शृण्वता सततं भक्त्या वाञ्छितं फलमाप्नुयात्। श्रीमत्स्यपुराणे प्रयागराज माहात्म्याष्टकं सम्पूर्णम्।